योगाय धर्माय संशिवाय च शान्ताय रक्षाय आत्मनः आत्मन् मातः ददातु मे ज्ञानम् मातः ददातु मे ज्ञानम् मातः ददातु मे ज्ञानम् विद्यां देहि मातः विद्यां देहि विद्यां देहि मातः विद्यां देहि आत्मसन्तुष्टितोषाय शान्ताय मोक्षाय दानं ददातु मे ज्ञानं दानं ददातु मे ज्ञानं दानं ददातु मे ज्ञानं भिक्षां देहि मातः विद्यां देहि विद्यां देहि मातः भिक्षां देहि धर्मकर्माय मोक्षाय कामभोगस्य वर्णाय ज्ञानसंस्थापनार्थाय Thank you.